हरिः ॐ। सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सद्वतस्प्रतवात्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वाञ्जद्भूताञ्जच्च भाव्यम् उतामृतत्वस्येषा नो जदन्नेनातिरोहति एतावानस्य महिमातोऽध्यायांश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत् पुरुषः पादोऽस्येह भवत् पुनः ततो विख्वं व्यकरामत्साशनानशने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यर्च्यत पश्चाद्भूमिमथो पुरः तस्माद्यज्ञात् सर्वहुतः सम्भृतं बृहदाज्यम् पशुंस्तांश्चकरे वायव्यानारण्याग्राम्याश्च जे तस्माद्यज्ञात् सर्वहुत अरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्मादशवा अजायन्त जेकेचो भयादतः गावो ह जज्ञिरे तस्माज्जाता अजावयः तञ्जज्ञं बर्हिः परोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या अर्घयश्च जे जत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरोपादा उच्येते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य जद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोतराद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्षणोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोतरात्तथा लोका अकल्पयन् जत्पुरुषेण हविखा देवा जज्ञमतन्वत वसन्तस्यासीदाज्जङ्ग्रेखम इधमः शरद्धविः सप्तास्यासन्परिधयस्त्रिः सप्तसमिधः कृताः देवा जज्ञन्तन्वाना अबध्नन् पुरुषं पशुम् जज्ञेन जज्ञमयजन्त देवास्तानि धर्मा निप्रथमान्यासन्न ते हनाकं महिमानः सचन्त जतर पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाभिदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमा द्वितीयवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः। पन्था विद्यते यनाय। प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते। तस्य योनिं परिपश्यन्ति धीरास्तस्मिन्हतस्थुर्भुवना निविश्वा। जो देवेभ्य आतपति जो देवानां पुरोहितः। पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये। रुचं ब्रह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्। जस्त्वैवं ब्राह्मणो विद्यात्तस्य देवा असन्वशे। श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम्। इष्णन्निखाणमुं म इखाण सर्वलोकं म इखाण। हरिः ओम्।